चतुर्भिश्च द्वाभ्यां पंचभिरेव च हूयते च पुनर्द्वाभ्यां तस्मै यज्ञात्मने नमः। अद्यतनीयः पाठः शुक्लयजुर्वेदसंहितायाम् अष्टमोऽध्यायः। अष्टमे अध्याये के विषयाः संकलिताः संहितायां प्रामुख्येन वयं जानीमः यत् चतुर्थाध्यायात् अष्टमान्तं यावत् अग्निष्टोमस्य वर्णनं प्राप्यते। अग्निष्टोमयागः यद्यपि श्रवणेन ज्ञायते यत् लघुकायः यागः अस्ति तथा न वर्तते, अपितु बृहत्कायः सोमयागस्य आधारयागः मूलयागः सोमसंस्थायाः आधारभूतः। अतः अष्टमे अध्याये तृतीय सवने आदित्यग्रह प्रभृतीनां ग्रहणम्। अत्र बहुविधाः ग्रहाः। ग्रह इत्युक्ते काष्ठनिर्मितं पात्रं यस्मिन् अथवा येषु पात्रेषु सोमरसस्य संकलनं देवभेदेन कर्मभेदेन क्रियाभेदेन विधीयते। अत्र प्रतिप्रस्थाता नामकः ऋत्विक् एतत् सर्वं सम्पादयति। अष्टमे अध्याये प्रथमः मन्त्रः उपयामगृहीतोऽस्यादित्येभ्यस्त्वा विष्ण ऊरुगायै खते सोमस्तगुं रक्षस्व मातुवादभन्न। सप्तमे उपांशु ग्रहादि सवनद्वयगताः मंत्राः पठिताः। इदानीम् अष्टमे तृतीय सवनस्य क्रियाः विचार्यन्ते। अनेन किं भवति? आदित्यग्रहं गृह्णाति। आदित्यः अदितिः अदितिः दितिश्च। तो आदित्यः अदितेः अपत्यं पुमान् आदित्यः तस्य कृते ग्रहं गृह्णाति। तथा च पूतभृतघटस्य सोमस्यापि आदित्यग्रहे वर्तते संयोगः। आदित्यस्य स्तुतो ब्रवीति कदाचन प्रयुच्छशुभे निपासि जन्मनि। हे आदित्य, हे भगवान आदित्य, कदापि त्वं हिंसको न भवसि, कदापि असौ मारकः न भवति। सोमरसेन सह यो हि सोमरसः आदित्याय संकलितः, तस्मिन् तेन रसेन सह दधिभागस्य सम्मेलनं विधीयते। अर्थात रसस्य दधनः सह संयोगः सम्मेलनं। यज्ञो देवेति देवानां प्रत्येति सोमनमा। पंचमः मंत्रः यदा सम्मेलनं क्रियते असौ एव प्रतिप्रस्थाता नामकः ऋत्विक्। तो दधना सह सोमरसस्य यह संयोगः
तस्य सम्मेलनं संपादयति तत्र पठनीयः मंत्रः विवस्वन्नादित्य। अयं मंत्रः सुप्रसिद्धः याज्ञिकानां क्षेत्रे याज्ञिकानां कर्मसु आशीर्वाद कर्मणि प्रयुक्तः वर्तते। स च मंत्रः अस्ति विवस्वन्नादित्ये खाते सोमपेथस्तस्मिन् मत्स्व श्रदस्मै नारो वचसे दधातन जदाशीर्दा दंपती वाममश्नुतः पुमान् पुत्रो जायते विन्दते वस्वधा विश्वाहारप एधते गृहे। क्वापि यो हि वैदिकः भवति अनेन मन्त्रेण यजमानाय आशीर्वचनं प्रयच्छति। अत्रापि आदित्यस्य संबोधनं विवस्वन् आदित्य, हे विवस्वन् आदित्य एष ते सोमपीठः सोमपानस्य स्थानं वर्तते। अयं यज्ञः यत्र तव कृते सोमस्य संकलनं भवति। अतः सोमपानं कृत्वा मत्स्वामत्तो भव, प्रसन्नो भव, मदतृप्तो तृप्तो भव। तथा च प्रार्थयति यजमानस्य पत्नी सदस्मै नरो वधसे दधातन। ये तत्र अन्ये ऋत्विजः मृताः विद्यन्ते तान् प्रति यजमानस्य पत्नी प्रार्थयति सदस्मै नरः वधसे दधातन। सत् श्रद्धावाचकः। श्रदस्मै नरः, तो श्रत यद्यपि तो बृहद्देवतायां श्रत इति उपसर्ग समः परिगीतः। तो श्रत दधातन श्रद्धां दधातन धारयत। बधा जदा आशीर्दा दंपति वामम अश्नुतः श्रीमतां कृपया। ये पंडिताः वृताः ऋत्विजः यज्ञे वृताः विद्यन्ते तेषां कृपया यजमानस्य पत्नी दंपति जायापति दंपति दंपति जंपति इत्यपि वामं वननीयं अभिलषितं कामम् अश्नुतः प्राप्नुतः। अयं भावः दंपत्योः मनसि यः कश्चित् भावः अभिलाषः मनसि वर्तते तस्य संपूर्तिः पंडितानां याज्ञिकानाम् आशीर्वचसा संभवति। दंपति वामम अश्नुतः किं पुमान् पुत्रो जायते। अत्र पुत्रस्य अभिलाषः कृतः। स च पुत्रः पुमान् भवेत्। पुत्रेण सह विशेषणं तच्च विशेषणं वर्तते पुमान्। अर्थात यः पुत्रः भवेत् पुंस्तुगुणसम्पन्नः पराक्रमयुतः विद्यया गुणेन च श्लाघ्यः विन्दते वसु तथा च असौ धनं प्राप्नोति। जानि कानि च पापानि तानि सर्वाण्यपि पापानि तस्मात् सकाशात् दूरे भवन्ति। अर्थात पापस्य पापानां वा लेशमात्रमपि यजमानस्य प्राप्तपुत्रे न भवेत्। प्रामुख्येन अत्र अष्टमे अध्याये तो समिष्ट जजुहोमः नभवी मंत्रैः
प्रचरणी होम षोडशिग्रह मंत्रा गर्गत्रिरात्रे गोसहस्रम दक्षिणा गोसहस्रम दक्षिणा तत्र दक्षिणायाम या पूरणी अंतिमा गौः वर्तते सा गौः रोहिणी संज्ञका। द्वादशः मंत्राः गवामयने महाव्रतीये ग्रह ग्रहण मंत्राः शत्रोत्थान मंत्राः सोमस्य विविधानि नामानि अवस्था विशेषेण प्रायश्चित्तीयाः मंत्राः संकलिताः विद्यन्ते। एतेषां मंत्राणाम् अत्र गूढ़ं चिंतनं कृतम् आचार्यैः महीधराचार्येण। वामम् अद्य सवितर्वामदिवो उपयामग्रहीतोऽस्य बृहस्पतिसुतस्य उपांशुग्रहान्तर्यामग्रहः इति ग्रहग्रहणमन्त्राः प्रामुख्येन विद्यन्ते। अगणा पत्नीवंशजोर्देवेन पत्नीवत ग्रहाः यस्ते अस्य शनिर्भक्षः। एकः पुनः प्रसिद्धः मन्त्रः देवकृतस्य नाशो वायजानामसे मानुष्यकृतस्य नाशो वायजानामसे पितृकृतस्य नाशो वायजानामस्य आत्मकृतस्य नाशो वायजानामस्य नाश एनासो वायजानामसे जच्चाहमेनो विद्वांश्चकार जच्चा विद्वांस्तस्य सर्वस्य नाशो वायजानामसि। अयं प्रसिद्धः मंत्रः। कथं प्रायश्चित्तार्थे वर्तते। यतो हि यजमानः भवतु ऋत्विक वा भवतु कश्चिदपि यो हि मनुष्यस्य शरीरधरः वर्तते स पापं नूनमेव करोति। तत्र पापे कदाचित् ज्ञात्वा ज्ञानेन कदाचित् अज्ञानेन असौ न जानाति यत् मया किं कृतम्। देवकृतस्य नाशो वायजानामसि देवकृतस्य देवसंबंध विषये यत् पापं मया आचरितं कृतं देव विषये किं पापं भवति। सूर्याय अर्घ्यं न दत्तं शालग्राम शिलायाः पूजनं न कृतं देव्याः मंदिरं दृष्ट्वा प्रणानं न विहितम् अन्यत्र मंदिरेषु गत्वा प्राणामादिकं न कृतं तत्सर्वं यत् पापम् आचरितं तस्य पापस्य शमनाय पठनीयोऽयं मन्त्रः भवति। देवकृतस्यैव यजनमसि। अवयजनमसि यत् पदं मंत्रे पठितं वर्तते अवपूर्वकः यजिः नाशने अब उपसर्ग योगेन यो हि यज धातुः तस्य नाशनम अर्थः अवयजनमसि नाशयामः नाशयामि। पितृकृतस्य पितृसंबंधिनं यत् पापं जैसे पिंड पितृयज्ञस्य परित्यागः एकोद्दिष्टस्य परित्यागः पार्वण श्राद्धस्य परित्यागः क्षयाहत इत्यस्य परित्यागः इति पितृकृतस्य पापस्य शमनार्थे अवयजनमसि। अपरः वर्तते आत्मकृतस्य। आत्मकृतस्य किं वर्तते यत् आत्मनिंदा स्वयमेव आत्मनिंदां प्रचारयति करोति तस्यापि पापस्य प्रायश्चित्तार्थे अयं होमः। अन्यत्र जच्च अहम ज्ञात्वा अज्ञात्वा वा ज्ञानाज्ञानाभ्यां पापं कृतं तत्सर्वम् अवयजनमसि।
समस्त यजि होमः नभभिः मंत्रैः स च होमः प्रयुक्तः समिन्द्रनो मनसानेख गोभिः सगुं शोरिर्भिर्माघवन् स्वगुस्वस्त्या संब्रह्मणा देवकृतं जलस्ति सं देवानां सुमतो यज्ञानागुस्वाहा इत्यतः आरभ्य नवमन्त्राः सन्ति। नवभिः मंत्रैः समिष्टयजुर्होमः विधीयते। अनेन प्रकारेण अस्मिन् अध्याये बहवः प्रायश्चित्तार्थ अवभृत होमः अवभृत स्नानस्य मंत्राः अपि संकलिताः। अवभृत निचिम्पुन निचेरुरसि निचिम्पुनः अवदेवर्कृतमेनो अयं मंत्रः यद्यपि अन्यत्रापि अन्यस्मिन् अध्याये संकलितः वर्तते, अवभृत स्नानं यज्ञान्ते विहितं वर्तते। तथा च गर्भपात दोषस्य निराकरणाय अनेके मंत्राः अत्र अस्मिन् अध्याये 63 मंत्राः पठिताः विद्यन्ते। तेषां समेषां मंत्राणां विशिष्टः कश्चित् अर्थः वर्तते। अयम् एकः प्रमुखः मंत्रः इडेरन्ते हव्ये काम्ये चंद्रे ज्योते दिते शिरे दिति सरस्वती महि विश्रुते। इडेरन्ते हव्ये काम्ये चंद्रे ज्योते दिति सरस्वती महि विश्रुते। एताते अग्न्ये नामानि देवेभ्यो मा सुकृतं ब्रूतात। 10 नामानि अत्र गोः 10 नामानि विद्यन्ते। गवां नामानि सन्ति। इडेरन्ते हव्ये काम्ये चंद्रे एताते अग्न्ये अग्न्या इति पदेन गोः शब्दस्य अर्थः भवति गौः। अनेन प्रकारेण अष्टमाध्याये तो मंत्राः संकलिताः। अष्टमाध्यायस्य शत्रुत्थानं देवानाम् आर्षं शत्रुत्थानं शत्रस्य रद्धिरस्य गन्मज्योति। अनेन मन्त्रेण शत्रुत्थान विषये चिन्तनं वर्तते। परमेष्ठभिः इन्द्रस्य मरुतश्च क्रयायो सोमस्य अवस्था विशेषेण नाम भेदः अपि कल्पितः। तथा च ऋजीषपात्रस्य अवभृत स्नानक्रमे एव ऋजीषपात्रं यत् वर्तते कलशं तस्य प्रक्षेपः समुद्रे स्नानस्थाने वा क्रियते विधीयते। अन्तिमः मंत्रः आपवस्व हिरण्यवदस्वत्सोमवीरवत बाजंगो मंतमा भरस्वाहा। अयम् अन्तिमः मंत्रः प्रायश्चित्तार्थकः मंत्रः। कथयति आपवस्व हिरण्यवत इति उद्गात्रि होमः भांक्षारोहणे यूपस्येति। यह यूपः यस्मिन् यूपे यूप इत्युक्ते स्तंभः यस्मिन् यूपे पशोः बन्धनं निबन्धनं क्रियते संज्ञापनाय। यदि तस्मिन् यूपे काकः समागत्य पक्षी विशेषः कायिका इति शब्दवाचकः काकः उपविशति तर्हि प्रायश्चित्तार्थे अयं मंत्रः पठनीयः। आपवस्व हिरण्यवदस्वत्सोमवीरवत। उद्गात्र होमः अनेन मंत्रेण होमः भवति। होमं कृत्वा समापयेत्। अष्टमः अध्यायः परिपूर्णः। ओम नमो भगवते वासुदेवाय।